हरि ओम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। सर्वेभ्यः नमः। व्यासविरचिता महाभारतान्तर्गत विष्णुसहस्रनामस्तोत्रम्। एतस्यापि प्रतिपदार्थं पूर्वं वयं कृतवन्तः। तत्र मम विद्यार्थिनः पृष्टवन्तः इति। तत्र कोविड् समये एतस्य मुद्रणम् आसीत्। तस्यापि कानिचन सेलेक्टेड् आडियोस् अत्र आरोसूर्य मध्ये अप्लोड् कुर्वन्तः स्मः। एतदपि उपयोगं कुर्वन्तु इति प्रार्थये। एतस्य मूलं शङ्करभाष्यं, किन्तु एत अर्थकथनसमये व्याकरणविषये किमपि विशेष अवधानं किमपि नासीत्। बालाः सरलसंस्कृतेन एतस्य अवगमनं प्राप्नुयुः, ते अवगच्छन्तु इति एव प्रयत्नः आसीत्। अतः तेलुगु वाळ्ळु कूडा यत्किञ्चित् संस्कृतज्ञानमस्ति चेदपि ఏమాత్రం సంస్కృత జ్ఞానం ఉన్నవాళ్ళు కూడా ఇది అర్థం చేసుకోగలరు, వాళ్ళు కూడా వినే ప్రయత్నం చేయొచ్చు. అందుకని ఈ విష్ణు కానీ అద్భుతంగా ఉందండి ఇది కూడా. అందుకని విష్ణు సహస్రనామ స్తోత్రం కూడా అందరూ కూడా ఆదరిస్తే చాలా బాగుంటుంది. శంకరాచార్యుల గారి భాష్యం ఆధారంగా చేసుకున్నాం కనుక ఇందులో అక్కడక్కడ ఉపనిషత్తుల విషయం, వేద విషయాల్లో కూడా చర్చలు వచ్చాయి. శృతి స్మృతి రెండు కూడా తలుచుకుంటూ చేశాము. కాకపోతే పిల్లలతోటి చర్చిస్తూ జరిగినట్టుగా ఉంటాయి. అక్కడక్కడ కొంచెం ఏదో కాస్త వినోదంగా మాట్లాడుకునేవి ఉంటాయి. వాళ్ళు అడిగిన వాటికి సందేహాలు నివృత్తి చేసినవి ఉంటాయి. అందుకని సాధారణంగా ఇది కూడా అందరూ కూడా ఆస్వాదించగలరు, మీ అందరికీ ఉపయోగపడాలి అని కోరుకుంటూ ఇది కూడా పంపిస్తున్నాము. శ్రద్ధగా వినగలరు. నమో నారాయణ. సర్వదృక్ ఇత్యుక్తే సర్వం ద్రష్టుం శక్నోతి. ఓకే, సర్వం పశ్యతి. సింహః శత్రునాశకః. ఓకే, సంధాత యత్ యత్ కర్మ కృతవంతః తేషాం కర్మణాం ఫలం దదాతి. సంధాత. అనంతరం సంధిమాన్ ఇత్యుక్తే ఏ ఏ తపః యజ్ఞం ఇత్యాదికం కుర్వంతి తత్ ఫలం సర్వం సహ ఆస్వాదయతి ఇత్యుక్తే ఫలం సహ స్వీకరోతి. సంధిమాన్ ఇత్యుక్తే స్థిరః ఇత్యుక్తే స్థిరం శాశ్వతం భవతి, చలనం వినా భవతి. అజః ఉత్తమ కార్యేషు జనాన్ ప్రోత్సాహయతి. దుర్మర్షణః చింతితం. మర్షణం ఇత్యుక్తే అసహనం. కిం అసహనం? సామాన్యం అసహనం న, అన్యేషాం ప్రగతిం దృష్ట్వా ఏతస్య కష్టం భవతి. ఓకే, తెలుగు భాష ఓర్వలేనితనం ఇది వదంతి. సహ యది ప్రగతి మార్గే అస్తి తర్हि తత్ ఏషః తత్ర ద్రష్టుం న శక్నోతి, తత్ సోఢుం న శక్నోతి. ఓకే, తత్ మర్షణం एकः दुर्गुणः सः. ओके, मर्षणम्. के अत्र राक्षसाः एतं दृष्ट्वा विष्णुं दृष्ट्वा तादृशं भावम् अनुभवन्ति, अतः दुर्मर्षणः इति. ओके, दुष्टानाम्. ओके, दुष्टैः मर्षणः दुर्मर्षणः. दुष्टुल చేత ఓర్వబడలేని వాడు. ఓకే, ఏ దుష్టాः సంతి తే ఏతం దృష్ట్వా మర్షణం అనుభవంతి. ఓకే, న సోఢుం శక్నువంతి. శాస్తా శృతి స్మృతిభిః శాసనం కరోతి. శాస్తా ఇత్యుక్తే శాసనం కరోతి. ఓకే, కథం శాసనం కరోతి? శృతి స్మృతి మధ్య యథా అస్తి తథా వ్యవహరణీయం ఇది శాసనం కరోతి. ఓకే, విశ్రుతాత్మ. ఓకే, విశ్రుత విశాల ఆత్మ స్వరూపః. अपि च सुरारिह. एतदेकं शब्दं वक्तुं प्रयत्नं कुर्वन्तु. अत्र ह इत्युक्ते किमुक्तं? सुर अरिह इत्युक्ते सुराणाम् अरिः इत्युक्ते देवतानां शत्रुः. अरिः इत्युक्ते शत्रुः. देवतानां शत्रुः कः? राक्षसः.
राक्षसानां हननं करोति। सुरारिह अस्तु अभवत् वा? अन्य श्लोकं तत् तावत्पर्यन्तं पूर्वं पठितम्। ओके अस्तु। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो अनिमिषः स्रग्वी वाचस्पतिरुधारधीः। गुरुः सर्वाः विद्याः उपदेशयति। गुरुतमः इत्युक्ते सामान्यानां कृते उपदेशः न, ब्रह्माण्डम् अपि उपदेशं करोति। विष्णुः ब्रह्मदेवम् अपि उपदिशति, अतः गुरुतमः। ओके अपि च धाम इत्युक्ते ज्योतिष, वस्तुतः धाम इत्युक्ते निवासस्थानं, गृहमिति वयं पूर्वं चिन्तितवन्तः। सामान्य निवासः न, ज्योतिस्वरूपः। ओके निवासस्थानमेव किन्तु प्रकाशस्वरूपः। सत्यः सत्यधर्मस्वरूपः। अरविन्द शृणोति वा? कुत्र अस्ति? किं पदम् उक्तवती? सत्यः। अस्तु। सत्यपराक्रमः पुस्तकम् अस्ति वा पुरतः? नास्ति वा? अस्तु। सत्यपराक्रमः इत्युक्ते तस्य पराक्रमः यदस्ति तत् सत्कार्याणां कृते उपयोगं करोति, अतः सत्यपराक्रमः। पराक्रमः अस्ति चेदेव न पर्याप्तं, तत् सत्कर्मणां कृते उपयोगं करोति चेदेव तस्य उपयोगः। अतः तस्य पराक्रमः सदुपयोगं करोति, पराक्रमं सदुपयोगं करोति इत्युक्ते व्यर्थ पराक्रमः नास्ति तस्य। ओके सु उपयोगित पराक्रमः। अपि च निमिषः अनिमिषः, अत्र पश्यतु द्वयमपि तत्र भिन्न शब्द, भिन्न इत्युक्ते तत्र किं तस्य अर्थः व्यतिरेक अर्थः भवति। इत्युक्ते निमिषः इत्युक्ते नेत्राणां तत्र अहमेव पिधानं करोति निमिषः। ओके तत्र अनिमिषः इत्युक्ते उद्घाटनम् इति। ओके अत्र निमिषस्वरूपः अपि अस्ति, अनिमिषस्वरूपः अस्ति। निमिषस्वरूपः कदा? सः सर्वदा योगे भवति इति कारणात् निमिषः अल्लु मूस्कुनुंगड। ओके निमिषस्वरूपः। अनिमिषः किमर्थम् इत्युक्ते सः ज्ञाननेत्रेण सर्वं तत् उद्घाट्य सर्वं पश्यति, अतः अनिमिषः। ज्ञानस्वरूपः इति अनिमिषः। योगनिद्रायां भवति इति कृत्वा निमिषः। ओके अनन्तरं स्रग्वी, स्रजा इति एकं शब्दं वयं पूर्वं पठितवन्तः। स्रजः इत्युक्ते एका माला इति अर्थः। अत्र स्रग्वी इत्युक्ते विजयमालां धरति, वैजयन्ती इति वा, एकं सर्वदा विजयमार्गे एव सः भवति। विजयमालां धृतवान् धरति इति। वाचस्पति रुधारधि क्षम्यतां वाचस्पति रुदारधीः इत्युक्ते वाचस्पति इत्युक्ते सः तस्य वाक् यदस्ति तस्य पतिः प्रभु इत्युक्ते तस्य वाक् तस्य कंट्रोल मध्ये भवति, वाचस्पतिः। ओके तस्य वाक् तस्य अधीने भवति, वाचस्पतिः। तत्र रुदारधीः इत्युक्ते यद् आवश्यकं तद् जनेभ्यः प्रत्यक्षं कृत्वा दर्शयितुं शक्नोति, सर्वं प्रत्यक्षं कर्तुं समर्थः अस्ति। कथं दर्शयितुं? न बुद्ध्या इत्युक्ते यत् ज्ञानम् आवश्यकं तत् ज्ञानं सः ददाति, अपेक्षितं ज्ञानं ददाति इति। अत्र शङ्करभाष्येपि अहं किमपि अत्र लिखितवती, तदपि एकवारं पठितुम् इच्छामि, पश्यामः। तत्रापि एतदेव धाम इति शब्दस्य
शङ्करभाष्ये विशेषेण किमपि दत्तवन्तः इति अत्र उदानदी एकवारं वदति वा तत् तदपि एकवारं वदामि। अत्र धाम इति एकं रुदारधि तद् अत्र वाक् ओके उदारधि इति तत्र यदि विभागं करोति कः अस्ति शब्दः वाचस्पतिरुधारधिः वाचस्पतिरुधारधिः इत्युक्ते वाक् इत्युक्ते विद्या ओके सर्वाः विद्या विद्या इति वा ज्ञानम् इति वा विद्यानाम् अधिपतिः इति चिन्तितं किल वाचस्पतिः इत्युक्ते वाक् प्रभुः इति अधिपति उदारधिः इत्युक्ते विशाल बुद्धिमान् उदार बुद्धिः अस्ति धीः इत्युक्ते बुद्धि धीः इत्युक्ते बुद्धि उदारः इत्युक्ते विशालता वैशाल्यम् ओके तस्य वस्तुतः तद्वयमपि एकस्मिन् नाम्ने तत्र नाम्नि एव ते वदन्ति एकस्मिन् नाम्नि एव ओके किन्तु पदद्वयं वस्तुतः वाचस्पति उदारधीः वाचस्पतिः उदारधीः किन्तु एकमेव नाम एव दत्तवन्तः ओके इत्युक्ते विद्यानाम् अधिपतिः यः विष्णुः अस्ति सः विशाल बुद्धिमान् ओके उदार धीः स्पष्टं वा स्पष्टम् अत्र धाम इति शब्दस्य नारायणो परञ्ज्योतिः इति एकं मन्त्रमस्ति इति अतः ज्योतिस्वरूपः इति ज्योतिस्थानम् इति धाम इति तत्र यत् नाम अस्ति तस्य अर्थं वदन्ति ओके नारायण परं इति शङ्करभाष्ये अस्ति परञ्ज्योतिः इति एकं मन्त्रमस्ति इति ओके स्पष्टमस्ति वा गुरुः सकलविद्यान् उपदेशति गुरुतमः ब्रह्माण्डम् अपि उपदिशति धाम ज्योतिस्वरूपस्थानं सत्यः सत्यधर्मस्वरूपः सत्यपराक्रमः इत्युक्ते सत्यकर्मणां कृते पराक्रमम् उपयोगं करोति इत्युक्ते न व्यर्थ पराक्रमः इत्युक्ते न निरुपयुक्त पराक्रमः निमिषः योगनिद्रायां नेत्रं निमील्य तिष्ठति नेत्र निमीलनम् इत्युक्ते क्लोजिंग ऐस् ओके अनिमिषः ज्ञानस्वरूपेण अनिमिषः सः ज्ञानस्वरूपः इति कारणात् अनिमिषः इति अस्ति अनिमिषः इति शङ्कराचार्यः किमपि उक्तवान् वा तद्विषये विशेषेण धाम ब्रह्मणः गुरुतमः पराक्रम निमिषः योगनिद्रायाम् इति अनिमिषः इत्युक्ते यः तदेव नेत्रं न निमीलयति अन्यदपि अतः शङ्कराचार्य मत्स्यस्वरूपः अतः अनिमिषः इति वण्डर्फुल् वर्ड् पश्यतु भवन्तः जानन्ति प्रायः मत्स्यस्वरूप मत्स्यावतारम् एतस्य किल मत्स्यं नेत्रं न निमीलयति जानन्ति सर्वदा नेत्रम् उद्घाट्य एव चाप उद्घाट्य एव भवति इति एषः मत्स्यस्वरूपः अपि अस्ति अतः अनिमिषः इति किल उत्तमम् स्पष्टमस्ति वा स्रग्वी टीपी शृणोति वा श्रीनिवास स्रग्वी विजयमालां धरति वाचस्पतिः उदार धीः वाचस्पतिः वाक् अधिपतिः वाचः अधिपतिः वाचस्पतिः वाचः इति शब्दस्य क्षम्यतां वाचः इति शब्दः वाक् शब्दस्य पञ्चमी विभक्ति ओके वाक् इति शब्दः अस्ति तस्य पञ्चमी विभक्ति अस्ति वाचः वाचः अधिपतिः अथवा वाचः पतिः वाचस्पतिः ओके वाचस्पतिः उदारधीः धीः इत्युक्ते पुनः धीमान् बुद्धिमान् इति आगच्छति धीः इत्युक्ते बुद्धिः ओके उदारधीः विशाल बुद्धिः ओके
విశాల బుద్ధిమాన్ వాచస్పతి చ విష్ణు. అగ్రణీర్గ్రామణి శ్రీమాన్ న్యాయో నేతా సమీరణ సహస్రమూర్ధా విశ్వాత్మ సంవృత సంప్రమర్దన. అగ్రణీ ఆగతం పశ్యతు అత్ర. అగ్రణీ ఏతద్ దృష్ట్వా ఏవ నామం స్థాపితవాన్ वा శ్రీనివాస్? స్వామి విష్ణు సహస్రనామే కదా. तस्य वस्तुतः दक्ष चेत् सम्यक् भवति, एषः न स्मृतवान्. अस्तु, अग्रणीः इत्युक्ते मुमुक्षूणां कृते मुमुक्षु. वस्तुतः मुमुक्षुः इत्युक्ते कः? यः उन्नतस्थानम् इच्छति सः. ओके, तान् ये जनाः उन्नतस्थानम् इच्छन्ति तान् अत्युन्नतस्थानं नयति इति अग्रणीः. अग्रे नयति इति अग्रणीः. ओके, अन्य ये अमेरिका गन्तुम् इच्छन्ति तत्र अग्रणी नयति इति. किं महोदय? अग्रणी अग्रणी इति एतस्य कम्पनी अस्ति उषा. अय्यो, अतः एव कथा प्रचलति. మధ్యలో ఆడియో పోయింది అందుకని. सः एकं चालयति, तस्य नाम अग्रणी इति. अस्तु, ओके. ग्रामणीः. ग्रामणीः इत्युक्ते सर्वेषां सर्वेषु श्रेष्ठः. अन्यदपि पश्यतु, ग्रामः इति शब्दस्य अर्थः समूहः इति अर्थः, ग्रूप् इति अर्थः तावदेव. एकं विलेज् इति कालान्तरे ग्रामः इति आगतम्. इत्युक्ते अल्पसङ्ख्यजनाः भवन्ति इति विलेज् इति, लघुस्थानम् इति किल. अतः अत्र ग्रामणीः इत्युक्ते सर्वप्राणिनां श्रेष्ठः. अत्र सर्वप्राणीः अपि अग्रे नयति. श्रीमान् इत्युक्ते प्रकाशवान्. पूर्वं वयं श्रीनिवासः इति पठितम्. कृपया शब्दानपि यथाशक्ति यदि कंपेर् कुर्मः, सामीप्यं पश्यामः, स्मरणं भवति. श्रीनिवासः इत्युक्ते लक्ष्मीं हृदये स्थापयति निवासः इति. अत्र श्रीमान् इत्युक्ते श्री इत्युक्ते प्रकाशः इति. सर्वेषाम् अपेक्षया अत्युन्नत प्रकाशमान् इति वदति. श्रीमान् इति शब्दस्य सर्वेषु उत्तमः प्रकाशमान् तेजस्वी इति. न्यायः तर्कस्वरूपः. लाजिक् इति किमपि वदन्ति किल, तर्कम् इत्युक्ते नेता. नेता सर्वं जगत् सर्वमपि सः निर्वहणं करोति, नयति. समीरणः. समीरणः समीरणः इत्युक्ते अत्र तु विश्वे सर्वान् नयति इति एव अत्रापि दर्शयति, किन्तु समीरशब्दस्य प्राणवायुः इति शब्दः इति अर्थः अस्ति. अतः शङ्कराचार्यः किं वदति इति पश्यामि, द्रष्टुमिच्छामि. पश्यतु, समीरणः इत्युक्ते सम् प्लस् ईरणः इति. इत्युक्ते प्राणवायुरूप इत्युक्ते एतेषां प्राणिनां सर्वेषामपि प्राणवायुः अपि विष्णुः एव. ओके, प्राणवायुस्वरूपः. विश्वे सर्वेषामपि प्राणवायुस्वरूपः. एतत् वस्तुतः प्राणवायुः अपि सम्पूर्णशरीरे वदन्ति किल, पञ्चविधाः सन्ति इति प्राणाः. पञ्चप्राणाः इत्युक्ते किम् जानन्ति वा? एकं तत्र पञ्चप्राणः अस्माकं श्वासः इति एकम्, ओके, अपि च उपरि उदानमिति एकम्, अपानमिति एकं, व्यानमिति एकं. पुनः अनन्तरं वदामि, तत् बहु भवति. पञ्चप्राणाः इत्युक्ते व्यान, अपान, उदान, तत् अस्ति प्राण. पञ्चप्राणयः इति अस्मासु एव सन्ति. वयं केवलं वायु यत् स्वीकुर्मः नासिकातः, तद् एकमस्ति. ओके, एतेषु पञ्चसु
तदेकम् अस्तु तद् किमिति अनन्तरम् एकवारं पश्यामः समीरणः इत्युक्ते अस्माकं प्राणिषु सर्वेषु प्राणस्वरूपः इति सहस्रमूर्धा मूर्धा इत्युक्ते शिरः सहस्रशिरः वयं पूर्वं चिन्तितवन्तः शतम् इति शब्दस्य सहस्रम् इति शब्दस्यापि किमपि इन्फैनैट् इति अनलिमिटेड् अनन्त इति अर्थः केवलं लिमिटेड् 1000 इति अर्थः नास्ति सहस्रम् इति न सहस्रमूर्धा इत्युक्ते तस्य बहवः शिरसः सन्ति अपि च विश्वात्मा विश्वस्य सर्वस्य आत्मस्वरूपः सहस्राक्षः अक्षः इत्युक्ते नेत्रं सहस्रनेत्राणि सहस्रनेत्राणि सहस्रशिरः अन्यत् सहस्रपात् सहस्रपादाः भवन्तः प्रायः भवन्तः जानन्ति श्रीनिवास मन्त्रपुष्पे आगच्छति किल सहस्राक्षः सहस्रमूर्धा सहस्रशीर्षः सहस्रपात् इति मन्त्रपुष्पेपि आगच्छति ओके एतत् सर्वमपि इत्युक्ते सर्वेषामपि अत्र एकम् उक्तवान् समीरणः इत्युक्ते प्राणाः सः एव इति ओके शिरः सर्वेषां शिरांसि सः एव अपि च सर्वेषां नेत्राणि सः एव अपि च पादाः अपि सः तस्य स्वरूपः एव इति अग्रे समीरणः एकं नाम एकः नामः वा तदेकं नाम नपुंसलिङ्गम् एकं नाम सहस्रमूर्धा एकं नाम वा सहस्रमूर्ध्ना मूर्ध्ना भवेत् मूर्ध्ना अस्ति वा मूर्धा अस्ति वा मूर्धा मूर्धा एव सहस्रमूर्धा सहस्रशिरः सहस्राक्षः सहस्रपात् मध्ये विश्वात्मा अस्तु वा अस्तु अग्रे गच्छामः आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अह संवर्तको वह्निः अनिलो धरणीधरः आवर्तनः पश्यतु अत्र सर्वमपि आवर्तनः निवृत्तात्मा संवृत्तिः सर्वम् एकस्य एकस्यापि एकं सम्पर्कः भवति लिङ्क् भवति आवर्तनः इत्युक्ते संसारचक्रं सर्वमपि परिवर्तयति इत्युक्ते सः सर्वमपि परिवर्तनं कर्तुं समर्थः निवृत्तः इत्युक्ते संसारबन्ध संसारात् संसारं सर्वं सः एव परिवर्तयति किन्तु संसारे सः न तिष्ठति ओके संसारे बद्धः न भवति संवृत्तिः इत्युक्ते पुनः सर्वमपि सः संसारं सर्वमपि तस्य उपरि एव अस्ति ओके अन्ते तस्य विचारेण एव संसारं सर्वं प्रचलति संसारं इत्युक्ते यावत् भूमि ओके यावत् विश्वम् ओके अत्र संसारं सर्वं सः परिवर्तयितुं शक्नोति ओके तत् विश्वं सर्वम् अपि च संसारे सर्वे सः बद्धः न भवति अपि च संसारे संसारं सर्वं तस्मिन्नेव अस्ति अपि च इतोपि सम्प्रमर्दनः सम्प्रमर्दनः इत्युक्ते अत्र रुद्रः शिवः यमः इत्यादि देवतान् स्वीकृत्य जनानां मर्दनम् इत्युक्ते हननम् अपि लयसमये हननमपि सः एव कारयति सः तस्य स्वरूपः एव अहः संवर्तकः अहः इत्युक्ते दिनम् अहोरात्रि इति वदामः किल अहोरात्रि इत्युक्ते अहः इत्युक्ते दिनं पगलु ओके अहः संवर्तकः इत्युक्ते सूर्यस्वरूपः तस्य सूर्यस्य कारणात् एव दिनं प्रभवति ओके दिनम् अत्र भवति अतः सूर्यस्वरूपः भूत्वा दिनानि
चालयति अह संवर्तकः। हृदय शृणोति वा? वह्निः वह्निः इत्युक्ते होमान् यज्ञयागादि होमान् यद् करोति, होमे यत् द्रव्यं स्थापयति, तत् द्रव्यं यस्य कृते दातव्यं तस्य कृते सः दापयति। एषः इदानीं किमपि तत्र वर्षस्य कृते यज्ञं करोति, यागं करोति, तर्हि हवसि सर्वं स्वीकृत्य इन्द्रस्य कृते ददाति। तदा कदाचित् अन्यत् किमपि पुत्रकामेष्टिं करोति, किमपि तत्र पुत्रः आवश्यकमिति यज्ञं करोति, तत्र यत् हविष्यं स्थापयति, तत् होमद्रव्यं सर्वमपि अन्यस्य ब्रह्मादेवस्य कृते सः एव ददाति इति। होमद्रव्यं तत्तत् देवतानां कृते ददाति इति वह्निस्वरूपः, वह्निः इति। अनिलः, वस्तुतः अनिलः इत्युक्ते वायुः इति, अतः तस्य आदिः नास्ति इति अर्थः अत्र वदन्ति। ओके, इत्युक्ते अन इति तस्य जन्म नास्ति इति शङ्करभाष्ये अस्ति, तत् दृष्ट्वा वदामि। धरणीधरः, धरणीधरः इत्युक्ते किं भवितुम् अर्हति? किञ्चित् ऊहां करोतु। భూమిని ధరించేవాడు, ధరించేవాడు. धरणीधरः, धरणी इत्युक्ते यस् भूमि, भूमिं सः धरति। कः भूमिं धरति? वराह, शेषावतारं, शेषावतारः एव भूमिं धरति। अतः शेषुः, अपि च द्वयं वदति एषः अत्र, शेषवराहरूपौ। आदिशेषः अपि भूमिं धरति, वराहरूपे अपि तत्र एषः भूमिम् आनीतवान् किल, भूमेः रक्षां कृत्वा सः आनीतवान्। ओके, तत्र विष्णुः एव वराहरूपेण गत्वा भूमिम् आनीतवान्। अतः शेषवराह अन्ते आदिशेषुः अपि एषः एव वराहरूपेण भूमिं धरति, शेषुरूपेण भूमिं धरति इति अत्र अर्थः। धरणीधरः इत्युक्ते भूमिं धरति इति। कथं भूमिं धरति? आदिशेषुरूपेण अपि धरति, वराहरूपेण अपि धरति इति अर्थः। स्पष्टं वा? अन्यद् अकार्डिङ्ग् टु स्केड्यूल् गच्छामि वा? चिन्ता नास्ति वा? अस्तु। सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुः जन्मनारायणो नरः। सुप्रसादः, सामान्यतया प्रसादः इत्युक्ते एव अनुग्रहणम्, अनुगृह्णाति इति अर्थः। अनुग्रहः मन्दिरेषु यत् प्रसादं ददाति तद् वस्तुतः उद्देशः भगवतः अनुग्रहः इति उद्देशः। तत् किमपि मिठाई, चक्रपొంగలి, लड्डु अभवत्। सुप्रसादः इत्युक्ते शिशुपालादीनाम् उपरि अपि कृपां दर्शयति। शिशुपाल इत्यादि राक्षसीनाम् उपरि अपि सः, राक्षसानाम् उपरि अपि सः कृपां दर्शयति इति सुप्रसादः। प्रसन्नात्मा तस्य प्रसन्न स्वभावी। विश्वधृक् इत्युक्ते विश्वं सर्वं धरति, प्रपञ्चं सर्वं। विश्वभुक् विश्वं सर्वं पालयति। धरति इत्युक्ते कः अर्थः? पालयति इत्युक्ते किम्? धरति इत्युक्ते संरक्षणं करोति, पालयति इत्युक्ते सर्वमपि कः दोषं करोति, कुत्र दोषं करोति इति दृष्ट्वा दण्डनं ददाति। ओके, विभुः भिन्न भिन्न रूपेषु दृश्यते। ओके,
विविधरूपेषु विभुः इति पदद्वयम् अक्षरद्वयं वयं पृथक् द्रष्टुं शक्नुमः। वि इत्युक्ते विविध, भूः इत्युक्ते अत्र प्राणि इति न अवताराणि। ओके, विविधरूपेषु तं द्रष्टुं शक्नुमः, पश्यामः इति। सत्कर्ता इत्युक्ते भक्तान् सत्करोति। शृण्वन्ति किल? मम किमपि वेगं नास्ति किल? भक्तान् सत्करोति। सत्कुरुतः इत्युक्ते भक्ताः विष्णुं सत्कुर्वन्ति। ओके, एकत्र भक्तान् एषः सत्करोति, अन्यत्र भक्ताः एतं सत्कुर्वन्ति इत्युक्ते भक्तैः सत्कारं प्राप्नोति। ओके, साधुः इत्युक्ते भक्तानां कृते सर्वाणि कार्याणि कृत्वा ददाति। ओके, कृत्वा दर्शयति। जन्युः इत्युक्ते यदा सः लय समये सर्वानपि लयकारः। ओके इति। नारायणः, नारायणः इति एकस्य शब्दस्य अत्र बहुषु तत्र प्रमाणं दर्शितवान् शङ्कराचार्यः। एकः एव अर्थः अस्ति, नराणां गम्यस्थानम्। अयनम् इत्युक्ते स्थानम्। ओके, नर इत्युक्ते नराः, नराणां गम्यस्थानं सः एव, तस्य समीपगमनमेव नराणां गम्यस्थानम्। अतः नारायणः। नरः इत्युक्ते भक्तान् परमधामं प्रति नयति, अतः नरः। ई नारायणः इति अत्र किञ्चिदेव वदामि, अत्र स्थगयित्वा भगवद्गीतां गच्छामि। पुनः प्रायः इतोपि श्लोकद्वयं वक्तव्यं प्रायः। अत्र पृष्ठसङ्ख्या 27 इति उक्तवती अद्य। 27 इति उक्तवती वा? 26 पर्यन्तं। वयं 27 पर्यन्तं। 26 समाप्तं। अतः तदेव इतः किमपि दृष्ट्वा वदामि वा इति पश्यामि। शङ्कराचार्यस्य तदुक्त्वा अत्र स्थगयामि। अत्र किमपि सन्देहः अस्ति वा? सर्वं स्पष्टमस्ति वा? नारायणः इति अहम् उक्तवती, नरसमूहस्य गम्यस्थानम् एषः महाभारते अस्ति इति। अन्यः अपि अर्थः अस्ति इति। नरः इति शब्दस्य आत्मा इति अर्थम्। ओके, आत्मा, आत्मा इत्युक्ते भगवतः अन्तः, अन्तःस्वरूपः। आकाशादयः सर्वे इत्युक्ते पञ्चभूताः सर्वे अपि ओके नाराः इति वदन्ति इति। इत्युक्ते नाराणां कार्यं पश्यति इति नारायणः इति एकः अर्थः। इत्युक्ते अत्र नर शब्दः आत्मा इति अस्ति। भगवतः यदि आत्मतः एव आकाशादि सर्वम् आगतम्। इत्युक्ते मानवस्य शरीरमेव पश्यतु, आत्मा अस्ति इति कारणादेव सर्व पञ्चभूतः अपि अस्माकं शरीरे एव सन्ति किल, तत् सर्वमपि आगतम्। अतः अस्माकम् अन्तः यः अस्ति सः एव नारायणः। ओके, अन्तः स्थित्वा सर्वाणि कार्याणि सः तत्र परिशीलयति इति नारायणः इति एकः अर्थः। आकाशादि रूपे अस्ति इति सः नारायणः इति वदन्ति। ओके, अत्र वस्तुतः स्थगयितुम् इच्छामि, किन्तु सर्वं स्पष्टमस्ति वा? सुप्रसादः राक्षसानां कृते, राक्षसानाम् उपरि, राक्षसः न वस्तुतः दुष्टानां, शिशुपालादयः इति। इत्युक्ते ये गर्वेण सन्ति, अहङ्कारेण सन्ति, तेषाम् उपरि
कृपां दर्शयति इति ओके प्रसन्नात्मा तस्य प्रसन्न स्वभावः ओके विश्वदृक् विश्वं सर्वं धरति ओके विश्वभुक् विश्वं सर्वं पालयति विभुः विविधेषु रूपेषु दर्शनं ददाति सत्कर्ता भक्तान् सत्करोति सत्कृत सत्कृतः इत्युक्ते सत्कारं प्राप्नोति भक्तैः सत्कृतः ओके साधुः भक्तानां कार्याणि सर्वाणि सः पालयति ओके करोति जह्नुः इत्युक्ते संहार समये ओके जीवानां लयं सः एव कारयति नारायणः नराणां गम्यस्थानम् अस्ति तर्हि अन्यदपि समापयामि वा भवती भगवद्गीता अस्तु तर्हि स्थगितम् अत्र 26